स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा अयंगौ कृष्णक्रमी दशदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यदक्षर पदप्रष्टं पात्रा हीलिंग जगद्भवे तत्सर्वं सत्यतां